मूकपञ्चशती स्तुतिशतकम्। पाण्डित्यं परमेश्वरी स्तुतिविधौ नैवाश्रयं ते गिरां वैरिञ्चान्यपि कुम्फनानि विगलत् कर्वाणि शर्वाणि ते। स्तोतुं त्वां परिफुल्लनीलनलिनश्यामाक्षि कामाक्षि मां वाचाली कुरुते तथापि नितरां त्वत्पादसेवादरः। तापिञ्चस्तभगद्विषे तनुभृतां दारिद्र्यमुद्राद्विषे संसाराख्यतमोमुषे पुररिपोः वामाङ्कसीमाजुषे कम्पातीरमुपेयुषे कवयतां जिह्वाकुटीं जग्मुषे विश्वत्राणपुषे नमोऽस्तु सततं तस्मै परज्योतिषे। ये सन्ध्यारुणयन्ति शङ्करजटा कान्तारचन्द्रार्भकं सिन्दूरारन्ति च ये पुरन्दरवधू सीमन्तसीमान्तरे पुण्यं ये परिपक्वयन्ति भुजतां काञ्चीपुरे माममी पायासुः परमेश्वर प्रणयिनीं पादोद्भवाः पांसवः। कामाडम्बरपूरया शचिरुचा कम्रस्मितानां त्विषां कामोरेरनुरागसिन्धुमधिकं कल्लोलितं तन्वती कामाक्षीति समस्तसज्जननुता कल्याणदात्री नृणां कारुण्याकुलमानसा भगवती कम्पातटे जृम्भते। कामाक्षी न पराक्रमप्रकटनं सम्भावयन्ती दृशा श्यामाक्षीरसहोदरस्मितरुचिं प्रक्षालिताशान्तरा। वामाक्षी जनमौलिभूषणमणिर्वाचां परा देवता कामाक्षीति विभाति कापि करुणा कम्पातटिन्यास्तटे। श्यामा काचन चन्द्रिका त्रिभुवने पुण्यात्मना मानने सीमाशून्यकवित्ववर्षजननी या कापि कादम्बिनी। मारारातिमनोविमोहनविधौ काचित्तमकन्दली कामाक्ष्याः करुणाकटाक्षलहरी कामाय मे कल्पताम्। प्रौढध्वान्तकदम्बके कुमुदिनी पुण्याङ्कुरं दर्शयन् ज्योत्स्नासङ्गमनेऽपि कोकमिथुनं मिश्रं समुद्भावयन् कालिन्दीलहरी दशां प्रकटयन् कम्रां नभस्यद्भुतां कश्चिन्नेत्रमहोत्सवो विजयते काञ्चीपुरेषूलिनः। तन्द्राहीनतमालनीलसुषमैः तारुण्यलीलागृहैः तारानाथकिशोरलाञ्छितकचैः ताम्रारविन्देक्षणैः मातः संशयतां मनो मनसि च प्रागल्भ्यनाडिन्दमैः कम्पातीरचरैकघनस्तनभरैः पुण्याङ्गुरैः शङ्करैः नित्यं निश्चलतामुपेत्य मरुतां रक्षाविधिं पुष्णति। ते। तेजस्सञ्चयपाटवेन किरणान् उष्णद्युतेर्मुष्णति। काचीदेशगतापि दीप्तिजननी विश्वान्तरे जृम्भते। काचिच्चित्रमहो स्मृतापि तमसां निर्वापिका दीपिका। कान्तैकेशरुचां चयैर्भ्रमरितं मन्दस्मितैः पुष्पितं। कान्त्या पल्लवितं तदैव पतयोः नेत्रत्विषा पत्रितं। कम्पातीरवनान्तरं विदधति कल्याणजन्मस्थली। काञ्चीमत्यमहामणिर्विजयते काञ्चित्कृपाकन्दली।